दिल्ल्याम् अद्यतः भारतीय जनता पार्टी इति दलस्य राष्ट्रियकार्यकारिण्याः द्विदिवसात्मकम् उपवेशनं प्रधानमन्त्रिणं मोदिनम् अमितशाहं भाजपादलस्याध्यक्षं समं कार्यकारिण्याः सर्वे सदस्याः सम्मिलिताः भविष्यन्ति। मार्गयात्रामपि विधास्यति प्रधानमन्त्री। G20 अध्यक्षतान्तर्गतम् अद्यतः दिवसद्वयात्मकम् उपवेशनं पुणे-नगरे आधारभूतसंरचनासमूहः निर्धारयिष्यति वैश्विकाधारभूतसंरचनायाः योजनाम्। भोपालनगरे थिंक 20 इत्याख्ये चिन्तनसम्मेलने देशेभ्यः विदेशेभ्यश्च विषयविशेषज्ञाः सम्मिलिताः भविष्यन्ति। निर्वाचनायोगेन राजनीतिकदलेभ्यः दूरस्थमतदानयन्त्रम् अद्य प्रदर्शयिष्यते। यन्त्रस्यास्य प्रयोगेण प्रवासी मतदातृभ्यः मतदानाय गृहजनपदेषु गन्तुमावश्यकता न भविष्यति। जोशीमठस्थले भवननिपातनमध्ये अद्य उच्चतमन्यायालये वादश्रवणं महत्त्वपूर्णम्। याचिकायां वर्तमानसङ्कटमालक्ष्य राष्ट्रियापत्कालस्य उद्घोषणा याचिता। क्रीडावार्तासु एकदिवसीय क्रिकेट स्पर्धासु भारतस्य ऐतिहासिकः विजयः। तृतीये द्वन्द्वे 17,300 धावनाङ्कैः श्रीलङ्कादलं पराजितं भारतीयदलेन। विराट कोहली शुभमन गिल क्रीडकयोः उत्कृष्टं प्रदर्शनम्। मोहम्मद सिराजेन चतुस्तोभाः अधिगृहीताः। हॉकी विश्वचषक स्पर्धायां भारत इंग्लैंड दलयोर्द्वन्द्वः समानस्तरे। दलाभ्याम् एकैकङ्कं प्राप्तम्। तथापि औसत दृष्ट्या चतुर्थे समूहे शीर्षत्वं भजते इंग्लैंड दलम्। अभिवादये, अहमस्मि प्रज्ञा। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ विशदीकृताः वार्ताः। भारतीय जनता पार्टी इति दलस्य राष्ट्रियकार्यकारिण्याः उपवेशनम् अद्यतः नवदिल्ल्यां प्रारप्स्यते। द्विदिवसात्मके अस्मिन् उपवेशने प्रधानमन्त्रिणा नरेन्द्रमोदिना, दलस्य राष्ट्रियाध्यक्षेण JP नड्डा, गृहमन्त्रिणा अमितशाहेन समं नैके केन्द्रीयमन्त्रिणः, प्रदेशानां मुख्यमन्त्रिणश्च दलस्य वरिष्ठनेतारश्च सम्मिलिताः भविष्यन्ति। प्रधानमन्त्री नरेन्द्र मोदी मंगलवासरे उपवेशनस्य समापनसत्रं सम्बोधयिष्यति। राष्ट्रियकार्यकारिण्याः उपवेशनस्य प्रथमे दिवसे अद्य प्रधानमन्त्री नरेन्द्र मोदी पटेल चौक इत्यस्मात् स्थलात् संसद मार्ग पर्यन्तं यात्रां विधास्यति। प्रदेशेषु सम्पत्स्यमानं विधानसभा लोकसभा निर्वाचनमालक्ष्य भाजपा इति दलस्य राष्ट्रियकार्यकारिण्याः उपवेशनं महत्त्वपूर्णं मन्यते। आर्थिक राजनैतिक सामाजिक विषयेष्वपि प्रस्तावचर्चा भविष्यति अस्मिन् उपवेशने। भारतस्य G20 इति अध्यक्षान्तर्गतम् आधारभूतसंरचना समूहस्य प्रथमोपवेशनं पुणे-नगरे आयोज्यते। अस्यायोजनं वित्तमन्त्रालयस्य आर्थिककार्यविभागः करिष्यति। अस्मिन् उपवेशने ऑस्ट्रेलिया ब्राजील देशौ सह-अध्यक्षौ स्तः। उपवेशने प्रमुखतया वित्तीय विषयेषु चर्चाः भविष्यन्ति। उपवेशने विकासस्य आर्थिक केन्द्ररूपेण नगराणां निर्माणार्थं, नगरी आधारभूत संरचनार्थं, वित्तीय साहाय्यार्थं, ऊर्जाक्षेत्रे आत्मनिर्भरता इत्यादयः विषयाः प्रबलतया प्रतिपाद्यन्ते। G20 13 देशानाम् आमन्त्रिताः प्रतिनिधयः अस्मिन् उपवेशने सहभागित्वं भजन्ति। 35 देशेभ्यः प्रायः 68 प्रतिनिधयः उपस्थास्यन्ति अस्मिन् उपवेशने। मध्यप्रदेशस्य राजधान्यां भोपालनगरे G20 इत्यस्य थिंक 20 इति चिन्तनसम्मेलनं प्रारप्स्यते। विदेशमन्त्रालयस्य संस्थानेन विकासशीलदेशेभ्यः अनुसन्धानसूचनासङ्घटनेन सम्मेलनमिदम् आयोज्यते। कुशाभाऊ ठाकरे अन्ताराष्ट्रिय सम्मेलनकेन्द्रे मुख्यमन्त्री शिवराज सिंह चौहानः अस्य द्विदिवसीय उपवेशनस्य शुभारम्भं विधास्यति। सम्मेलने प्रायः 44 देशेभ्यः 300 संख्याकाः प्रतिनिधयः उपस्थास्यन्ति। तत्रैव G20 इत्यस्य सदस्यदेशानां 70,100 मन्त्रिणः प्रतिनिधयश्च भागं ग्रहीष्यन्ति।
सम्मेलने अर्थव्यवस्थया समं नैकेषु वैश्विकप्रकरणेषु चर्चा भविष्यति। भारतस्य G20 अध्यक्षता देशस्य पर्यटनक्षेत्रस्य विकासाय अपि महत्वपूर्णमस्ति। ये एक अवसर भी है जिसमें प्रत्येक राज्य की जो विभिन्नता हो, जो विरासत हो, जो सुंदरता हो, वो भी हम शोकेस और प्रेजेंट कर सकते हैं अंतर्राष्ट्रीय लेवल पर। आपको ये ज़रूर ख्याल रखना होगा कि ये पहली बार भारत G20 के अध्यक्ष बने हैं और ये पहली बार हम इतना महत्वपूर्ण इंटरनेशनल इवेंट को हम होस्ट करेंगे भारत में। तो हमारे लिए एक बहुत ही महत्वपूर्ण अवसर है जिस पर हम जितने भी हमारे जो प्रायोरिटीज़ हैं, हमारे जो नैरेटिव्स हैं, ग्लोबल एजेंडा पे ले आएँ और हमारी तरफ से जो हम कंट्रीब्यूट कर सकते हैं ग्लोबली, जैसे मैंने कहा डिजिटल ट्रांसफॉर्मेशन में या रिन्यूएबल एनर्जी में, लाइफस्टाइल फॉर एनवायरनमेंट है, सस्टेनेबल डेवलपमेंट गोल्स हैं, कैसे ग्रोथ को बढ़ाया जाए, ये हमारे लिए मुद्दे हैं जो प्राथमिकताएं हैं। उच्चतम न्यायालयो अद्य उत्तराखण्ड प्रदेशस्य जोशीमठे भूमिस्खलन सम्बद्ध याचिकायां वादश्रवणं करिष्यति। जोशीमठे भूस्खलनम् अधिकृत्य चिह्नितक्षेत्रस्य गृहेषु क्षतेः संकटं वीक्ष्य होटल मलारी इन्, होटल माउंट व्यू इत्येतयोः ध्वस्तीकरणाय रविवासरे कार्याचरणं विहितम्। जोशीमठे अधुना यावत् 23,700 गृहेषु क्षतिः अभवत्। तत्रत्य दुःस्थितिं विलोक्य स्वामी अवमुक्तेश्वरानन्दः सरस्वती जोशीमठ प्रकरणस्य अनुक्षणं वादश्रवणस्यपि च संकटमेतत् राष्ट्रियापतिति घोषयितुम् अध्यर्थनां कृतवान्। अस्माकं देशस्य नैर्वाचनप्रणाल्याम् आगामि दिवसेषु दूरस्थमतदानयन्त्रप्रयोगः भवितुं शक्यते। एतस्य यन्त्रस्य प्रयोगः अद्य निर्वाचनायोगेन पक्षतः राजनीतिकदलानां समक्षं विधास्यते। दूरस्थमतदानयन्त्रस्य प्रदर्शनसमये निर्वाचनायोगस्य प्राविधिकविशेषज्ञसमितेः सदस्याः अपि उपस्थिताः भविष्यन्ति। दूरस्थमतदानयन्त्रस्य प्रयोगं विधाय प्रवासीनां मतदातॄणां सहभागितायां परिष्कारविषये अपि चर्चा भविष्यति। वस्तुतः दूरस्थमतदानयन्त्रं विद्युत्मतदानयन्त्रस्य एव परिवर्तितसंस्करणमस्ति, यस्य प्रयोगः ते मतदातृणः करिष्यन्ति ये राज्येषु मतदानसमये स्वीयगृहात् दूरे निवसन्ति। तैः मतदानाय स्वीयगृहजनपदे गन्तव्यमासीत्। परमस्य प्रयोगं यदि भविष्यति तर्हि तादृक्प्रवासी मतदातृभ्यः स्वीयमताधिकारप्रयोगार्थं स्वीयगृहजनपदानां यात्रा न आवश्यकी भविष्यति। सार्वजनिकक्षेत्रस्य एकेन संस्थानेन एतस्य निर्माणं विहितमासीत्। लोकसभाध्यक्षः ओम बिरला कीनिया तंजानिया देशयोः यात्रायामस्ति। तेन कीनिया यात्रायै नवदिल्लीतः प्रस्थितः। ओम बिरला जनवरी मासस्य 21 दिनाङ्कपर्यन्तं केन्या तंजानिया अनयोः संसदीय प्रतिनिधिमण्डलस्य नेतृत्वं वक्ष्यति। सः कीनियायां तत्रत्यैः राष्ट्रपतिना, उपराष्ट्रपतिना, संसदः अध्यक्षेण च सह चर्चिष्यति। एतदतिरिच्य सः तंजानियायाः उपराष्ट्रपतिना, संसदः अध्यक्षेणापि सह चर्चां विधास्यति। बिरलायाः यात्रेयं द्विपक्षीयसम्बन्धेभ्यः महत्वपूर्णा अस्ति। अस्यां यात्रायां संसत्सदस्याः चिराग पासवानः, मनोज कोटकः, एस फाङ्गनोनश्चापि तेन सह भविष्यन्ति। एभिः सह लोकसभाध्यक्षस्य विशेषकर्तव्याधिकारी राजीव दत्ता अपि यात्रायां सम्मिलितो भविष्यति। ओम बिरला द्वयोः देशयोः प्रवासी भारतीयैः सहापि मेलनं विधास्यति। षड्विंशतितमे राष्ट्रीय युवा महोत्सवस्य अद्यान्तिमो दिवसो अस्ति। केन्द्रीय मन्त्री अनुराग सिंह ठाकुरः अद्य कर्णाटक प्रदेशस्य धारवाड़े षड्विंशतितमस्य राष्ट्रीय युवा महोत्सवस्य समापन कार्यक्रमे भागग्रहणं करिष्यति। जनवरी मासस्य 12 दिनाङ्कात् एषः महोत्सवः आरब्धः आसीत्, यस्य विषयः अस्ति विकसित युवा विकसित भारतम्। महोत्सवस्य आयोजनं कर्णाटक प्रशासनस्य सहयोगेन केन्द्रीय युव कार्यक्रम खेल मन्त्रालयेन विहितम्। स्विट्जरलैंड देशस्य दावोस नगरे अद्यारभ्य विश्वार्थिक मंचस्य वार्षिकोपवेशनस्य आयोजनम् आरप्स्यते।
एतदुपवेशनं जनवरी मासस्य 20 दिनाङ्कं यावत् अनुवर्तते, यस्मिन् यूक्रेन सङ्कटं, वैश्विकमुद्रास्फीतिः, जलवायुपरिवर्तनसदृशानि प्रकरणानि चर्चयितुं सम्भाव्यन्ते। उपवेशने शिक्षाविदः, निवेशिकाः, विशेषज्ञाः तु सन्ति एव, सममेव व्यापारिक-राजनीतिकनेतारः अपि भागं ग्रहीष्यन्ति। सम्मेलनाय स्विस् प्रशासनं 5,000 सैन्यकर्मिणः नियोजयति। मेगा शिखर सम्मेलनावधौ दावोस नगरे 700 प्रतिनिधीनाम् आगमनस्य सम्भावना। यूक्रेन देशस्य राष्ट्रपतिः व्लादिमीर ज़ेलेन्स्किः अस्मिन् सम्मेलने आभासीय माध्यमेन बुधवासरे सम्मिलितो भविष्यति। क्रीडा वार्तासु भारतीय क्रिकेट दलेन नूतनं कीर्तिमानं स्थापितम्। तिरुवनन्तपुरम् इत्यत्र क्रीडिते एकदिवसीय द्वन्द्वे भारतेन श्रीलङ्का दलं 17,300 धावनाङ्कैः पराभूतम्। अयम् एकदिवसीय स्पर्धायाः धावनाङ्कदृष्ट्या बृहत्तमो विजयः। पूर्वं क्रीडयितुं निर्णयं स्वीकुर्वत् भारतीयदलं श्रीलङ्कादलाय जेतुम् 91,300 धावनाङ्कानां लक्ष्यं स्थापितवत्। प्रत्युत्तरे श्रीलङ्कादलेन 73 धावनाङ्काः एव समर्जिताः। हॉकी विश्वचषक स्पर्धायां रविवासरे भारत इंग्लैंड दलयोर्मध्ये स्पर्धा समानाङ्केन सम्पन्ना जाता। अस्यां स्पर्धायाम् आरम्भतः एव द्वन्द्वः अवलोकितः। राउरकेला इत्यस्य बिरसा मुण्डा क्रीडाङ्गणे एषा स्पर्धा क्रीडिता। समस्थितौ उभौ दलौ एकमेकम् अङ्कादेव सन्तोषितौ। गतवर्षे बर्मिंघम राष्ट्रमण्डल क्रीडासु उभौ दलौ 4-4 अङ्कैः समावस्थायां क्रीडितौ। भारतेन प्रथमे द्वन्द्वे स्पेन दलं 2-0 इत्यङ्कैः परास्तीकृतमासीत्। इंग्लैंड दलेन वेल्स दलं 5-0 इत्यङ्कैः पराजितमासीत्। भारतीय दलम् अधुना स्वीयाम् अग्रिमां स्पर्धां जनवरी मासस्य 19 दिनाङ्के वेल्स दलेन सह क्रीडिष्यति। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।